अभिवादये अहमस्मि गवीश द्विवेदी। यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य कुर्यात् सेमिकॉन प्लांट इत्यस्य संयन्त्रस्य उद्घाटनं। नवसंघटिते जनपदे वावथराद इत्यत्र 20 कोटि रूप्यकाणां विकासपरियोजनानां स्थापयेत् आधारशिला। जैनधर्मस्य तीर्थंकरस्य भगवतः महावीरस्य जन्मजयन्ती अद्य। प्रधानमन्त्री नरेन्द्र मोदी गान्धीनगरस्य ऐतिहासिके सांस्कृतिके अथ आध्यात्मिकरिक्थे कोबा तीर्थे कुर्यात् सम्राट् सम्प्रति संग्रहालयस्य उद्घाटनम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य कुर्यात् बिहारयात्राम्। राजगीरस्थितस्य नालन्दा विश्वविद्यालयस्य दीक्षान्तसमारोहे भवेत् असौ सम्मिलिता। पश्चिमैशियावर्ति संघर्षं समापयितुं पाकिस्तानापेक्षया भारतस्य भवितुमर्हति समुचिता मध्यस्थता। इस्राएल देशस्य विशेषदूतया फ्लेउर हसन इत्यनया अभिव्यक्तं यत् भारतस्य सर्वैः देशैः साकं सम्बन्धाः सन्ति अनुकूलाः। एशियन बॉक्सिंग चैंपियनशिप इत्येतस्यां प्रतियोगितायां भारतीय मुष्टिक्रीडकानां विजयारम्भः। प्रीति पवारः दीपकः च प्रागुपान्त्यचक्रे प्रविष्टवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी अद्य गुजरात प्रवासं कुर्यात्। असौ गान्धीनगरे सम्राट् सम्प्रति संग्रहालयस्य उद्घाटनं कुर्यात्। संग्रहालयः एषः कोबा इत्यत्र महावीर जैन आराधना केन्द्र परिसरे स्थापितः अस्ति। एतस्मिन् च जैनरिक्थानि, अहिंसाख्यापिकाः, दुर्लभकलाकृतयः, प्राचीनपाण्डुलिपयः अथ मूर्तयः प्रदर्शिताः सन्ति। एतेन सहैव प्रधानमन्त्री साणन्द GIDC अहमदाबाद इत्यत्र केन्स् सेमिकॉन प्लांट इत्यस्य संयन्त्रस्यपि उद्घाटनं कुर्यात्। एतत् संयन्त्रम् आउट्सोर्स्ड् सेमिकण्डक्टर असेम्ब्ली एण्ड टेस्ट इत्येतदर्थं समर्पितं भवेत्। यदा च संयन्त्रस्य एतस्य सर्वचरणानि पूर्णानि भविष्यन्ति तदा एतस्य उत्पादनक्षमता प्रतिदिनं 63 लाख यूनिट् परिमिता भविष्यति। अनेन हि संयन्त्रेण भारते सेमिकण्डक्टर इति अभियानं नूतनां गतिं प्राप्नुयात्। सहैव प्रधानमन्त्री नवसंघटितं वावथराद जनपदम् अपि गच्छेत्। तत्र च 20 सहस्रकोटि रूप्यकात्मिकीनां विकासपरियोजनानां शुभारम्भं शिलान्यासं च असौ कुर्यात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य प्रभृति एप्रिल मासस्य प्रथमदिनाङ्कपर्यन्तं बिहार-कर्णाटकराज्ययोः यात्रायां भवेत्। एतन्मध्ये राष्ट्रपतिवर्या अद्य बिहारराज्यस्य राजगीरस्थितस्य नालन्दा विश्वविद्यालयस्य दीक्षान्तसमारोहे सम्मिलिता भवेत्। एतस्य अनन्तरम् असौ कर्णाटकराज्यस्य तुमकुरुस्थिते श्रीसिद्धगङ्गामठे डॉ श्री श्री शिवकुमार महास्वामीजीवर्यस्य 19अधिकैकशततमे जन्मदिने अथ गुरुवन्दनसमारोहे अपि सम्मिलिता भवेत्। गतदिने लोकसभायां बैंककोषाणां ग्राहकैः समं जायमानां प्रवञ्चनां समाश्रित्य उत्थापितस्य प्रश्नस्य प्रत्युत्तरे केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या संसूचितवती यत् RBI इत्यस्य पक्षतः बैंककोषेभ्यः दिङ्निर्देशाः पूर्वमेव प्रसारिताः। डिजिटल फ्रॉड इत्येतां प्रवञ्चनाम् अवरोद्धुं नैकानि प्रारूपाणि च निर्मितानि सन्ति इति। 4-5 कानूनन के तहत सीक्रेसी मेंटेन करना और किसी के साथ शेयर नहीं करना इसका फ्रेमवर्क है। इसके तहत जो भी पकड़ा जाते हैं जहां फ्रॉड या कुछ डेटा शेयरिंग हुआ है उसके ऊपर एक्शन का भी रिकॉर्ड है बैंक में। ठीक है, अगर इनके क्षेत्र में कोई एक शिकायत ऐसा हुआ है उसका मंत्रालय को या DFS को या RBI को इन्होंने अगर
खबर भेजते हैं, एक्शन उसके ऊपर भी जरूर लेंगे। मगर ये नहीं कह रही हूँ कि जो है वो काफी है। ये भी मैं कहना चाहती हूँ कि अलर्ट हाई लेवल पर रखा गया ये डिजिटल फ्रॉड्स के ऊपर। इसीलिए मैं मेंबर को ये विषय बताना चाहती कि इतना सारा फ्रेमवर्क में इसका सुलझाने के रास्ता भी है। इलेक्ट्रॉनिक कॉम्पोनेंट मैन्युफैक्चरिंग स्कीम इत्येतस्य अन्तर्गतं केन्द्रप्रशासनेन 29 संख्याकाभ्यः परियोजनाभ्यः स्वीकृतिः प्रदत्ता अस्ति। केन्द्रीय सूचना प्रौद्योगिकी मंत्री अश्विनी वैष्णवः एताभ्यः परियोजनाभ्यः स्वीकृतेः परिपत्राणि प्रदत्तवान्। एतासु परियोजनासु आहत्य 4,100,700 कोटिरूप्यकाणां निवेशः भविष्यति। केन्द्रीय मंत्री अश्विनी वैष्णवः एतस्मिन् अवसरे कथितवान् यत् ECMS इत्येतस्य कार्यक्रमस्य अन्तर्गतम् अधुना यावत् आहत्य 75 परियोजनाभ्यः स्वीकृतिः प्रदत्तं गता। तत्र हि 28 परियोजनानां निर्माणकार्याणि समारब्धानि सन्ति इति। We approved the next tranche of applications for electronics component manufacturing scheme. And with this, we now have total of 75 factories, 75 projects which are approved for the ECMS program. Another major landmark today is, out of the 75 project approvals, by now 28 projects have started construction already. 28 projects have started construction already. So that is a very major progress, because people are very keen on achieving scale in the electronics component. लोकसभाध्यक्षः ओम बिरला इत्येषः संसद्भवने यूरोपीय संसदः भारत सम्बद्ध प्रतिनिधिमण्डलस्य प्रमुखया एञ्जेलिका नीब्लर इत्यनया अथ अन्यैः सदस्यैः साकं मेलनम् अकरोत्। उपवेशनावधौ भारत यूरोप इत्यनयोः रणनीतिकसहभागिताम् इतोपि सुदृढां कर्तुं बहुमूल्येषु पक्षेषु चर्चा जाता। एतस्मिन् अवसरे यूरोपीय संघाय संसदीय मैत्री समूहस्य प्रथमम् उपवेशनमपि तत्र समनुष्ठितं गतं। तदनु उभौ पक्षौ संसदीय सहयोगस्य सम्बन्धान् प्रबलीकर्तुं स्वप्रतिबद्धतां पुनरावर्तितवन्तौ। बिहार राज्यस्य मुख्यमंत्री नीतीश कुमारः बिहार विधान परिषदः सदस्यतायाः त्यागपत्रं ह्यः लिखितवान्। तस्य च त्यागपत्रं स्वीकृत्य विजय चौधरी इत्येषः अथ विधान परिषदः सदस्यः संजय गांधी च विधान परिषदं गतौ आस्ताम्। विधान परिषदः अध्यक्षः अवधेश नारायण सिंहः तत्र कथयत् यत् मुख्यमन्त्रिणः नीतीश कुमारस्य त्यागपत्रं स्वीकृतं गतम् इति। भाजपा इत्येतस्य दलस्य प्रतिनिधिमण्डलं ह्यः नवदिल्लीस्थिते निर्वाचनसदने निर्वाचनायोगं मिलितवत्। एतस्मिन् प्रतिनिधिमण्डले केन्द्रीयमन्त्रिणः पीयूष गोयलः, किरेन रिजिजू इत्यसौ, डॉक्टर सुकांत मजूमदारः, भाजपा दलीयः राष्ट्रीय महासचिवः, सांसदः अरुण सिंहः, सांसदः अनिल बलूनी इत्येषः, ओम पाठकः च सम्मिलिताः भवन्। एतन्मध्ये भाजपा इत्येतस्य दलस्य प्रतिनिधिमण्डलेन निर्वाचनायोगेन साकं निर्वाचनप्रक्रियासम्बद्धेषु महत्त्वपूर्णविषयेषु वार्तां कृत्वा ज्ञापनपत्रम् अभ्यर्पितम्। अत्र अवधौ केन्द्रीयमन्त्री किरेन रिजिजू इत्यसौ निरूपितवान् यत् अधुना देशस्य 5 राज्येषु निर्वाचनं निर्धारितमस्ति, परञ्च पश्चिमबङ्गालराज्ये स्थितिः अतिचिन्तायुता अस्ति इति। एक पिटीशन देने आए हैं। ये बहुत ही गंभीर पिटीशन, बहुत ही महत्वपूर्ण एक विषय लेके आए हैं। अभी जो चुनाव हो रहे हैं 5 राज्यों में, उसमें से सबसे विशेषकर पश्चिम बंगाल में चुनाव को पूरा हाईजैक करने के लिए, लोकतंत्र को पूरा कब्जा करके, लोगों को अपना मत देने का अधिकार को वंचित रख करके, डरा धमका करके पश्चिम बंगाल में जो तबाही मचा रखा है, वहाँ के मुख्यमंत्री ममता बनर्जी और तृणमूल कांग्रेस ने जो हालात बना के रखा है, उसको लेकर के गंभीर चर्चा इलेक्शन कमीशन ऑफ इंडिया के साथ हम लोगों ने बैठक की।
इलेक्शन कमीशन पूरे टीम अधिकारियों के साथ हम लोगों का एक एक पॉइंट को सुना और हमने एक एक पॉइंट बारीकी से बताया। केंद्रीय माध्यमिक शिक्षा परिषदा पश्चिमैशियावर्ति देशेषु 12शी कक्षायाः छात्रेभ्यः वैकल्पिक मूल्यांकन योजनापरा अधिसूचना प्रकाशिता अस्ति। एतस्याः योजनायाः अन्तर्गतं बहरीन, ईरान, कुवैत, ओमान, कतर, सऊदी अरब, यूएई इत्येतेषां छात्राणां परिणामाः घोषयिष्यन्ते। वस्तुतः एषु देशेषु वर्तमानपरिस्थितिभिः नियमितपरीक्षायोजनं न सम्भवम् अभवत्, यतः सीबीएसई इति परिषदा छात्रहितानि ध्यात्वा आन्तरिकमूल्यांकनस्य शैक्षणिकाभिलेखस्य च आधारेण परिणामोद्घोषणपरः अयं निर्णयः स्वीकृतः। परिषदा विद्यालयेभ्यः नियतदिशानिर्देशानां पालनं समयेन च परिणामाङ्कान् स्थापयितुं निर्देशाः प्रदत्ताः सन्ति, येन छात्राः निष्पक्षतया समयबद्धान् परिणामाङ्कान् अवाप्नुयुः इति। देहली पर्यटन परिवहन विकास निगमेन दिल्ली प्रशासन आयोज्यमानः सप्ताहावधिकः अन्ताराष्ट्रीय चलच्चित्र महोत्सवः दिल्ल्याः विभिन्नस्थानेषु आयोज्यते। चलच्चित्राणां प्रदर्शनं, विशिष्टसत्राणि, मञ्चीयचर्चाः, सांस्कृतिकसन्ध्याः च एतस्मिन् सम्मिलिताः सन्ति। अयं महोत्सवः भव्योद्घाटनेन सहैव प्रसिद्धैः अभिनेत्रीभिः सततं शोभायमानः अस्ति। अनेन सहैव IFFD 2026 इत्येतेन दिल्ल्याः सांस्कृतिककालान्तरे महत्त्वपूर्णं स्थानमपि सिद्धम्। अवधेयमस्ति यत् एतस्मिन् महोत्सवे देशविदेशेभ्यः सपादैकशतं चलच्चित्राणां प्रदर्शनं विधीयते इति विशेषः। समग्रे देशे अद्य महावीरजयन्ती सश्रद्धं सोल्लासं च आचरिता भवेत्। महावीरः अथवा वर्धमानमहावीरः जैनधर्मस्य अन्तिमः 24तमः तीर्थङ्करः आसीत्। अयं हि चैत्रमासस्य शुक्लपक्षस्य त्रयोदश्यां तिथौ जन्म प्राप्नोत्। वस्तुतः अस्य एव जन्मदिनं महावीरजयन्ती इति नाम्ना उच्यते। जैनधर्मप्रसारकः भगवान् महावीरः मानवसमाजाय अहिंसा, संयम, सहास्तित्वपरान् सन्देशान् प्रदत्तवान्। वस्तुतः ते सन्देशाः अद्यापि कालोपयोगिनः सन्ति इति। मंगोलिया देशे जायमानायाम् ऐषमः एशियन बॉक्सिंग चैंपियनशिप इत्येतस्यां प्रतियोगितायां भारतीयमुष्टामुष्टिक्रीडकैः विजयारम्भः कृतः अस्ति। भारतस्य प्रीतिपवारः, दीपकः च स्वकीयं द्वन्द्वं विजित्य प्रागुपान्त्यचक्रे प्रविष्टवन्तौ। साम्प्रतं प्रागुपान्त्यचक्रे दीपकस्य साम्मुख्यं जॉर्डन देशस्य ज़ेयाद इशास इत्यनेन साकं भवेत्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।